नमो नमः। सप्तमी कक्षायाः रुचिरा इति पाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अस्मिन् अनुशिक्षणे व्याकरणांशस्य अध्ययनं भवति। अधुना वयं विशेष्य विशेषणभावः इति विषयं पठामः। अत्र विषयद्वयम् अस्ति। प्रथमं विशेष्यं, द्वितीयं विशेषणम् इति। वयं सामान्ये दैनिके व्यवहारे विशेष्य विशेषणयोः प्रयोगं कुर्मः एव। यथा सिंहः क्रूरः अस्ति, एतत् प्रसिद्धं नगरम् अस्ति। लता शुष्का अस्ति, शीतं जलं पिबामि। उष्णं खाद्यं खादतु। सर्वे जनाः स्वादिष्टं भोजनम् इच्छन्ति। एतेषु वाक्येषु किं विशेष्यपदं किंच विशेषणपदम् अस्ति इति ज्ञानम् अपि भवेत् खलु। अतः सर्वप्रथमम् अत्र विशेषणस्य विषये पठामः। किं नाम विशेषणम्? कस्मिंश्चित् वाक्ये यत् पदम् अन्यस्य पदस्य वैशिष्ट्यं बोधयति तत् पदं विशेषणं भवति। अर्थात् यस्य पदस्य उच्चारणेन अन्यपदस्य गुणानां बोधः भवति तत् पदं विशेषणपदम् इति उच्यते। यथा बालकः सुन्दरः इति। अस्मिन् वाक्ये पदद्वयम् अस्ति। प्रथमं बालकः इति पदं, द्वितीयं सुन्दरः इति पदम्। पश्यन्तु, यस्य पदस्य उच्चारणेन अन्यपदस्य गुणानां बोधः भवति तत् पदं विशेषणपदम् इति उच्यते खलु। अत्र सुन्दरः इति पदस्य उच्चारणेन बालकः इति पदस्य गुणस्य बोधः भवति। अतः सुन्दरः इति पदं विशेषणपदम्। बालकः कीदृशः अस्ति? बालकः सुन्दरः अस्ति। अर्थात् बालकः सुन्दरत्वगुणयुक्तः अस्ति। सुन्दरत्वं बालकस्य वैशिष्ट्यम् अस्ति। अतः वक्तुं शक्नुमः यत् विशेषणपदम् अन्यपदस्य विशेषतां द्योतयति। अधुना विशेष्यस्य विषये पठामः। किं नाम विशेष्यम्? विशेषणेन युक्तं पदं विशेष्यम् इति उच्यते। अर्थात् यस्मिन् वाक्ये यस्य पदस्य विशेषता कथ्यते अथवा वर्णनं क्रियते तत् पदं विशेष्यं भवति। यथा बालकः सुन्दरः इति। पश्यन्तु, विशेषणेन युक्तं पदं विशेष्यम् इति उच्यते खलु। अत्र सुन्दरः इति विशेषणपदम् अस्ति। सुन्दरः इति विशेषणेन युक्तं पदं किम् अस्ति? बालकः इति पदं सुन्दरः इति विशेषणेन युक्तं पदम् अस्ति। अतः बालकः इति विशेष्यपदम्। अत्र बालकस्य वर्णनम् अस्ति। कः सुन्दरः अस्ति? बालकः सुन्दरः अस्ति। अर्थात् अत्र बालकस्य वर्णनम् अस्ति। सुन्दरत्वं बालकस्य वैशिष्ट्यं बोधयति। अतः वक्तुं शक्नुमः यत् वैशिष्ट्ययुक्तं पदं विशेष्यं भवति। अर्थात् यस्मिन् वाक्ये यस्य पदस्य विशेषता कथ्यते अथवा वर्णनं क्रियते तत्पदं विशेष्यं भवति इति। अधुना पश्यामः यत् वाक्ये विशेषणपदस्य बोधः कथं भवति इति। पश्यन्तु, यत्र कीदृशः, कीदृशं, कीदृशी इत्यादि पदानि उपयुज्य प्रश्नः भवति तत्र विशेषणपदस्य बोधः भवति। यथा पुंलिङ्गे बालकः सुन्दरः। अत्र प्रश्नः कथं भवति पश्यामः। बालकः कीदृशः? एतस्य प्रश्नस्य उत्तरे स्वयमेव विशेषणपदम् आगच्छति, बालकः सुन्दरः इति। अत्र सुन्दरः इति विशेषणपदम् अस्ति। नपुंसकलिङ्गे यथा पुस्तकं स्थूलम्। अत्र प्रश्नः भवति पुस्तकं कीदृशम् इति। तदा अस्य उत्तरं भवति पुस्तकं स्थूलम् इति। अत्र स्थूलम् इति विशेषणपदम् अस्ति। स्त्रीलिङ्गे यथा बालिका सुन्दरी। अत्र प्रश्नः भवति बालिका कीदृशी? अस्य उत्तरं भवति बालिका सुन्दरी इति। अत्र सुन्दरी इति विशेषणपदम् अस्ति। अधुना पश्यामः यत् वाक्ये विशेष्यपदस्य बोधः
कथं भवति पश्यन्तु। यत्र कः, किं, का इत्यादि पदानि उपयुज्य प्रश्नः भवति तत्र विशेष्यपदस्य बोधः भवति। यथा पुंलिङ्गे बालकः सुन्दरः, अत्र प्रश्नः कथं भवति पश्यामः। कः सुन्दरः इति। एतस्य प्रश्नस्य उत्तरे स्वयमेव विशेष्यपदम् आगच्छति, बालकः सुन्दरः इति। अत्र बालकः इति विशेष्यपदम् अस्ति। नपुंसकलिङ्गे पुस्तकं स्थूलम्, अत्र प्रश्नः भवति किं स्थूलम्, तदा अस्य उत्तरं भवति पुस्तकं स्थूलम्। अत्र पुस्तकम् इति विशेष्यपदम् अस्ति। स्त्रीलिङ्गे बालिका सुन्दरी, अत्र प्रश्नः भवति का सुन्दरी, अस्य उत्तरं भवति बालिका सुन्दरी इति। अत्र बालिका इति विशेष्यपदम् अस्ति। एवं विशेषणानि त्रिषु लिङ्गेषु भवन्ति, यथा उत्तमः, उत्तमा, उत्तमं, नूतनः, नूतना, नूतनं, पुरातनः, पुरातनी, पुरातनं, सुन्दरः, सुन्दरी, सुन्दरम् इत्यादीनि। अस्तु तावत्। इदानीं वयं कानिचन पुंलिङ्गे उदाहरणानि पश्यामः। प्रथमं तावत् प्रथमा विभक्तेः एकवचनस्य उदाहरणानि। यथा शुकः हरितः अस्ति, हंसः श्वेतः वर्तते, काकः कृष्णः भवति। एतेषु वाक्येषु क्रमशः शुकः, हंसः, काकः इति एतानि पदानि विशेष्यपदानि भवन्ति। पुंलिङ्गे प्रथमा विभक्तौ एकवचने सन्ति। तथैव क्रमशः हरितः, श्वेतः, कृष्णः इति एतानि पदानि विशेषणपदानि भवन्ति। पुंलिङ्गे प्रथमा विभक्तौ एकवचने सन्ति। पश्यन्तु, अत्र विशेष्य विशेषणयोः लिङ्गं, वचनं, विभक्तिः च समाना वर्तते। इतोपि स्थूलः पुरुषः अस्ति, कृशः युवकः अस्ति, उत्तुङ्गः हिमालयः वर्तते। एतेषु वाक्येषु क्रमशः पुरुषः, युवकः, हिमालयः इति एतानि पदानि विशेष्यपदानि भवन्ति। पुंलिङ्गे प्रथमा विभक्तौ एकवचने सन्ति। तथैव क्रमशः स्थूलः, कृशः, उत्तुङ्गः इति एतानि पदानि विशेषणपदानि भवन्ति। पुंलिङ्गे प्रथमा विभक्तौ एकवचने सन्ति। पश्यन्तु, अत्र विशेष्य विशेषणयोः लिङ्गं, वचनं, विभक्तिः च समाना वर्तते। इदानीं प्रथमा विभक्तेः द्विवचनस्य उदाहरणानि पश्यामः। यथा उन्नतौ युवकौ स्तः, वामनौ पुरुषौ स्तः, दीर्घौ दण्डौ स्तः। एतेषु वाक्येषु क्रमशः युवकौ, पुरुषौ, दण्डौ इति एतानि पदानि विशेष्यपदानि भवन्ति। पुंलिङ्गे प्रथमा विभक्तौ द्विवचने सन्ति। तथैव क्रमशः उन्नतौ, वामनौ, दीर्घौ इति एतानि पदानि विशेषणपदानि भवन्ति। पुंलिङ्गे प्रथमा विभक्तौ द्विवचने सन्ति। पश्यन्तु, अत्र विशेष्य विशेषणयोः लिङ्गं, वचनं, विभक्तिः च समाना वर्तते। इतोपि पूर्णौ घटौ स्तः, श्वेतौ हंसौ स्तः, पठन्तौ छात्रौ स्तः। एतेषु वाक्येषु क्रमशः घटौ, हंसौ, छात्रौ इति एतानि पदानि विशेष्यपदानि भवन्ति। पुंलिङ्गे प्रथमा विभक्तौ द्विवचने सन्ति। तथैव क्रमशः पूर्णौ, श्वेतौ, पठन्तौ इति एतानि पदानि विशेषणपदानि भवन्ति। पुंलिङ्गे प्रथमा विभक्तौ द्विवचने सन्ति। पश्यन्तु, अत्र विशेष्य विशेषणयोः लिङ्गं, वचनं, विभक्तिः च समाना वर्तते। इदानीं प्रथमा विभक्तेः बहुवचनस्य उदाहरणानि पश्यामः। यथा शुकाः हरिताः सन्ति, वृक्षाः विशालाः सन्ति, छात्राः अध्ययनरताः सन्ति। एतेषु वाक्येषु क्रमशः शुकाः,
वृक्षाः, छात्राः इति एतानि पदानि विशेष्यपदानि भवन्ति। पुंलिङ्गे प्रथमा विभक्तौ बहुवचने सन्ति। तथैव क्रमशः हरिताः, विशालाः, अध्ययनरताः इति एतानि पदानि विशेषणपदानि भवन्ति। पुंलिङ्गे प्रथमा विभक्तौ बहुवचने सन्ति। पश्यन्तु, अत्र विशेष्य विशेषणयोः लिङ्गं वचनं विभक्तिः च समाना वर्तते। इतोपि युद्धरताः वीराः सन्ति, पूर्णाः घटाः सन्ति, रिक्ताः चषकाः सन्ति। एतेषु वाक्येषु क्रमशः वीराः, घटाः, चषकाः इति एतानि पदानि विशेष्यपदानि भवन्ति। पुंलिङ्गे प्रथमा विभक्तौ बहुवचने सन्ति। तथैव क्रमशः युद्धरताः, पूर्णाः, रिक्ताः इति एतानि पदानि विशेषणपदानि भवन्ति। पुंलिङ्गे प्रथमा विभक्तौ बहुवचने सन्ति। पश्यन्तु, अत्र विशेष्य विशेषणयोः लिङ्गं वचनं विभक्तिः च समाना वर्तते। इदानीं स्त्रीलिङ्गस्य प्रथमा विभक्तौ त्रिषु वचनेषु विशेष्य विशेषणभावस्य अध्ययनं कुर्मः। इदानीं वयं कानिचन स्त्रीलिङ्गे उदाहरणानि पश्यामः। प्रथमं तावत् प्रथमा विभक्तेः एकवचनस्य उदाहरणानि, यथा उन्नता बालिका धावति, वामना महिला अस्ति, मलिना नदी अस्ति। एतेषु वाक्येषु क्रमशः बालिका, महिला, नदी इति एतानि पदानि विशेष्यपदानि भवन्ति। स्त्रीलिङ्गे प्रथमा विभक्तौ एकवचने सन्ति। तथैव क्रमशः उन्नता, वामना, मलिना इति एतानि पदानि विशेषणपदानि भवन्ति। स्त्रीलिङ्गे प्रथमा विभक्तौ एकवचने सन्ति। पश्यन्तु, अत्र विशेष्य विशेषणयोः लिङ्गं वचनं विभक्तिः च समाना वर्तते। इतोपि उन्नता कपाटिका अस्ति, लघ्वी पेटिका अस्ति, रुग्णा महिला अस्ति। एतेषु वाक्येषु क्रमशः कपाटिका, पेटिका, महिला इति एतानि पदानि विशेष्यपदानि भवन्ति। स्त्रीलिङ्गे प्रथमा विभक्तौ एकवचने सन्ति। तथैव क्रमशः उन्नता, लघ्वी, रुग्णा इति एतानि पदानि विशेषणपदानि भवन्ति। स्त्रीलिङ्गे प्रथमा विभक्तौ एकवचने सन्ति। पश्यन्तु, अत्र विशेष्य विशेषणयोः लिङ्गं वचनं विभक्तिः च समाना वर्तते। अधुना प्रथमा विभक्तेः द्विवचनस्य उदाहरणानि पश्यामः। रुग्णे वृद्धे स्तः, स्थूले अजे स्तः, सुन्दर्यौ बालिके स्तः। एतेषु वाक्येषु क्रमशः वृद्धे, अजे, बालिके इति एतानि पदानि विशेष्यपदानि भवन्ति। स्त्रीलिङ्गे प्रथमा विभक्तौ द्विवचने सन्ति। तथैव क्रमशः रुग्णे, स्थूले, सुन्दर्यौ इति एतानि पदानि विशेषणपदानि भवन्ति। स्त्रीलिङ्गे प्रथमा विभक्तौ द्विवचने सन्ति। पश्यन्तु, अत्र विशेष्य विशेषणयोः लिङ्गं वचनं विभक्तिः च समाना वर्तते। इतोपि विकसिते कलिके स्तः, तीक्ष्णे छुरिके स्तः, दीर्घे नलिके स्तः। एतेषु वाक्येषु क्रमशः कलिके, छुरिके, नलिके इति एतानि पदानि विशेष्यपदानि भवन्ति। स्त्रीलिङ्गे प्रथमा विभक्तौ द्विवचने सन्ति। तथैव क्रमशः विकसिते, तीक्ष्णे, दीर्घे इति एतानि पदानि विशेषणपदानि भवन्ति। पश्यन्तु, अत्र विशेष्य विशेषणयोः लिङ्गं वचनं विभक्तिः च समाना अस्ति। इदानीं प्रथमा विभक्तेः बहुवचनस्य उदाहरणानि पश्यामः। हरिताः लताः सन्ति, रक्ताः मालाः सन्ति, उन्नताः अट्टालिकाः सन्ति। एतेषु वाक्येषु क्रमशः लताः, मालाः, अट्टालिकाः
इति एतानि पदानि विशेष्यपदानि भवन्ति। स्त्रीलिङ्गे प्रथमाविभक्तौ बहुवचने सन्ति। तथैव क्रमशः हरिताः, रक्ताः, उन्नताः इति एतानि पदानि विशेषणपदानि भवन्ति। स्त्रीलिङ्गे प्रथमाविभक्तौ बहुवचने सन्ति। पश्यन्तु, अत्र विशेष्य विशेषणयोः लिङ्गं वचनं विभक्तिः च समाना वर्तते किल। इतोपि हरिताः मरीचिकाः सन्ति, रक्ताः मरीचिकाः सन्ति, कुपिताः महिलाः कलहं कुर्वन्ति। एतेषु वाक्येषु क्रमशः मरीचिकाः, मरीचिकाः, महिलाः इति एतानि पदानि विशेष्यपदानि भवन्ति। स्त्रीलिङ्गे प्रथमाविभक्तौ बहुवचने सन्ति। तथैव क्रमशः हरिताः, रक्ताः, कुपिताः इति एतानि पदानि विशेषणपदानि भवन्ति। स्त्रीलिङ्गे प्रथमाविभक्तौ बहुवचने सन्ति। पश्यन्तु, अत्र विशेष्य विशेषणयोः लिङ्गं वचनं विभक्तिः च समाना वर्तते। इदानीं नपुंसकलिङ्गस्य प्रथमाविभक्तौ त्रिषु वचनेषु विशेष्य विशेषणभावस्य अध्ययनं कुर्मः। इदानीं वयं कानिचन नपुंसकलिङ्गे उदाहरणानि पश्यामः। प्रथमं तावत् प्रथमाविभक्तेः एकवचनस्य उदाहरणानि, यथा जलं निर्मलम् अस्ति, जलं मलिनम् अस्ति, जम्बीरफलम् आम्लम् अस्ति। एतेषु वाक्येषु क्रमशः जलं, जलं, जम्बीरफलम् इति एतानि पदानि विशेष्यपदानि भवन्ति। तथैव क्रमशः निर्मलं, मलिनं, आम्लम् इति एतानि पदानि विशेषणपदानि भवन्ति। इतोपि युतकं स्वच्छम् अस्ति, युतकं मलिनम् अस्ति, मोदकं मधुरम् अस्ति। एतेषु वाक्येषु क्रमशः युतकं, युतकं, मोदकम् इति एतानि पदानि विशेष्यपदानि भवन्ति। तथैव क्रमशः स्वच्छं, मलिनं, मधुरम् इति एतानि पदानि विशेषणपदानि भवन्ति। अधुना प्रथमाविभक्तेः द्विवचनस्य उदाहरणानि पश्यामः। यथा कदलीफले पीते स्तः, भव्ये मन्दिरे स्तः, जीर्णे मन्दिरे स्तः। एतेषु वाक्येषु क्रमशः कदलीफले, मन्दिरे, मन्दिरे इति एतानि पदानि विशेष्यपदानि भवन्ति। तथैव क्रमशः पीते, भव्ये, जीर्णे इति एतानि पदानि विशेषणपदानि भवन्ति। पश्यन्तु, अत्र विशेष्य विशेषणयोः लिङ्गं वचनं विभक्तिः च समाना वर्तते। इतोपि पुष्पे सुन्दरे स्तः, आम्रफले मधुरे स्तः, कमले नीले स्तः। एतेषु वाक्येषु क्रमशः पुष्पे, आम्रफले, कमले इति एतानि पदानि विशेष्यपदानि भवन्ति। तथैव क्रमशः सुन्दरे, मधुरे, नीले इति एतानि पदानि विशेषणपदानि भवन्ति। अधुना प्रथमाविभक्तेः बहुवचनस्य उदाहरणानि पश्यामः। यथा पुरातनानि भवनानि सन्ति, मधुराणि फलानि सन्ति, उन्नतानि मन्दिराणि सन्ति। एतेषु वाक्येषु क्रमशः भवनानि, फलानि, मन्दिराणि इति एतानि पदानि विशेष्यपदानि भवन्ति। तथैव क्रमशः पुरातनानि, मधुराणि, उन्नतानि इति एतानि पदानि विशेषणपदानि भवन्ति। इतोपि स्वच्छानि वस्त्राणि सन्ति, मलिनानि युतकानि सन्ति, विशालानि द्वाराणि सन्ति। एतेषु वाक्येषु क्रमशः वस्त्राणि, युतकानि, द्वाराणि इति एतानि पदानि विशेष्यपदानि भवन्ति। तथैव क्रमशः स्वच्छानि, मलिनानि, विशालानि इति एतानि पदानि विशेषणपदानि भवन्ति। अवधानेन शृण्वन्तु, नपुंसकलिङ्गवाक्येषु अपि पुंलिङ्गवत्
विशेष्य विशेषणयोः लिंगम वचनम विभक्तिः च समाना भवति। यथा शुष्कं पत्रं पतति, स्थूले पुस्तके स्तः, दीर्घाणि यानानि धावन्ति। एतेषु वाक्येषु क्रमशः पत्रं, पुस्तके, यानानि इति एतानि पदानि विशेष्यपदानि भवन्ति। तथैव क्रमशः शुष्कं, स्थूले, दीर्घाणि इति एतानि पदानि विशेषणपदानि भवन्ति। पश्यन्तु, अत्र अपि विशेष्य विशेषणयोः लिंगं वचनं विभक्तिः च समाना वर्तते। यस्मिन् वचने विशेष्यम् अस्ति तस्मिन् एव वचने विशेषणमपि अस्ति। यदि विशेष्यम् एकवचने अस्ति तर्हि विशेषणम् अपि एकवचने एव भवति। यदि विशेष्यं द्विवचने अस्ति तर्हि विशेषणम् अपि द्विवचने एव भवति। यदि विशेष्यं बहुवचने अस्ति तर्हि विशेषणमपि बहुवचने एव भवति। यस्मिन् लिंगे विशेष्यम् अस्ति तस्मिन् एव लिंगे विशेषणम् अपि अस्ति। यदि विशेष्यं पुंलिंगे अस्ति तर्हि विशेषणम् अपि पुंलिंगे एव भवति। यदि विशेष्यं स्त्रीलिंगे अस्ति तर्हि विशेषणम् अपि स्त्रीलिंगे एव भवति। यदि विशेष्यं नपुंसकलिंगे अस्ति तर्हि विशेषणम् अपि नपुंसकलिंगे एव भवति। यस्यां विभक्तौ विशेष्यम् अस्ति तस्याम् एव विभक्तौ विशेषणम् अपि अस्ति। विशेष्यं यदि प्रथमा विभक्तौ अस्ति तर्हि विशेषणम् अपि प्रथमा विभक्तौ। विशेष्यं यदि द्वितीया विभक्तौ अस्ति तर्हि विशेषणम् अपि द्वितीया विभक्तौ। विशेष्यं यदि तृतीया विभक्तौ अस्ति तर्हि विशेषणम् अपि तृतीया विभक्तौ भवति। इति एवं प्रकारेण सर्वासु विभक्तिषु भवति। अधुना एतानि वाक्यानि पश्यन्तु। क्रूरः सिंहः गर्जति, पतितं बालकं पश्यति, कुपितेन रावणेन जटायुः मारितः, निर्धनाय वृद्धाय धनं ददाति, दुष्टात् चोरात् बिभेति, उत्तमस्य अध्यापकस्य शिष्यः अस्ति, हरिते वृक्षे फलम् अस्ति। पश्यन्तु, एतेषु वाक्येषु क्रमशः सिंहः, बालकं, रावणेन, वृद्धाय, चोरात्, अध्यापकस्य, वृक्षे इति एतानि पदानि विशेष्यपदानि भवन्ति। तथैव क्रमशः क्रूरः, पतितं, कुपितेन, निर्धनाय, दुष्टात्, उत्तमस्य, हरिते इति एतानि पदानि विशेषणपदानि भवन्ति। अत्र सप्तसु विभक्तिषु अपि विशेष्य विशेषणपदयुक्तानि वाक्यानि सन्ति। पश्यन्तु, क्रूरः सिंहः गर्जति। पश्यन्तु, क्रूरः सिंहः गर्जति इत्यत्र क्रूरः इति प्रथमा विभक्तेः पदं, सिंहः अपि प्रथमा विभक्तेः पदम् अस्ति। यदि विशेष्यं प्रथमायां विभक्तौ अस्ति तर्हि विशेषणम् अपि प्रथमायां विभक्तौ एव भवति। पतितं बालकं पश्यति। यथा पतितं बालकं पश्यति इत्यत्र पतितम् इति द्वितीया विभक्तेः पदं, बालकम् इति अपि द्वितीया विभक्तेः पदम् अस्ति। यदि विशेष्यं द्वितीयायां विभक्तौ अस्ति तर्हि विशेषणम् अपि द्वितीयायां विभक्तौ एव भवति। कुपितेन रावणेन जटायुः मारितः इत्यत्र अपि कुपितेन इति तृतीया विभक्तेः, रावणेन इति अपि तृतीया विभक्तेः पदम् अस्ति। यदि विशेष्यं तृतीयायां विभक्तौ अस्ति तर्हि विशेषणम् अपि तृतीयायां विभक्तौ एव भवति। निर्धनाय वृद्धाय धनं ददाति। यथा निर्धनाय वृद्धाय धनं ददाति इत्यत्र निर्धनाय इति चतुर्थी विभक्तेः, वृद्धाय इति अपि चतुर्थी विभक्तेः पदम् अस्ति। यदि विशेष्यं चतुर्थ्यां विभक्तौ अस्ति तर्हि विशेषणम् अपि चतुर्थ्यां विभक्तौ एव भवति। दुष्टात् चोरात् बिभेति इत्यत्र अपि दुष्टात् इति पंचमी विभक्तेः,
चोरात् इति अपि पंचमी विभक्तेः पदम् अस्ति। यदि विशेष्यं पंचम्यां विभक्तौ अस्ति तर्हि विशेषणमपि पंचम्यां विभक्तौ एव भवति। उत्तमस्य अध्यापकस्य शिष्यः अस्ति इत्यत्र अपि उत्तमस्य इति षष्ठी विभक्तेः अध्यापकस्य इति अपि षष्ठी विभक्तेः पदम् अस्ति। यदि विशेष्यं षष्ठी विभक्तौ अस्ति तर्हि विशेषणम् अपि षष्ठी विभक्तौ एव भवति। सप्तमी विभक्तौ हरिते वृक्षे फलम् अस्ति। हरिते इति सप्तमी विभक्तेः वृक्षे इति अपि सप्तमी विभक्तेः पदम् अस्ति। यदि विशेष्यं सप्तम्यां विभक्तौ अस्ति तर्हि विशेषणमपि सप्तम्यां विभक्तौ एव भवति। एतावत् पर्यन्तं पुंलिङ्गे उदाहरणानि दृष्टानि। अधुना स्त्रीलिङ्गस्य उदाहरणवाक्यानि पश्यामः। उन्नता बालिका धावति, दुष्टां शूर्पणखां ताडयति, दीर्घया लतया वृक्षः आच्छादितः, आञ्जनेयः पतिव्रतायै सीतायै अङ्गुलीयकं ददाति, दीर्घायाः कपाटिकायाः यन्त्रं पतति, कुरूपायाः पूतनायाः स्तनं पिबति, सत्यायां वार्तायां विश्वसिति। पश्यन्तु, एतेषु वाक्येषु क्रमशः बालिका शूर्पणखां लतया सीतायै कपाटिकायाः पूतनायाः वार्तायाम् इति एतानि पदानि विशेष्यपदानि भवन्ति। तथैव क्रमशः उन्नता दुष्टां दीर्घया पतिव्रतायै दीर्घायाः कुरूपायाः सत्यायाम् इति एतानि पदानि विशेषणपदानि भवन्ति। विशेषणानि विशेष्यानि च समानविभक्तौ सन्ति। तद्यथा उन्नता बालिका धावति इत्यत्र पश्यन्तु, उन्नता इति प्रथमा विभक्तेः पदम् अस्ति, बालिका इत्यपि प्रथमा विभक्तेः पदम् अस्ति। दुष्टां शूर्पणखां ताडयति इत्यत्र दुष्टां इति द्वितीया विभक्तेः, शूर्पणखाम् इत्यपि द्वितीया विभक्तेः पदम् अस्ति। दीर्घया लतया वृक्षः आच्छादितः इत्यत्र अपि दीर्घया इति तृतीया विभक्तेः, लतया इत्यपि तृतीया विभक्तेः पदम् अस्ति। पतिव्रतायै सीतायै अङ्गुलीयकं ददाति, पतिव्रतायै इति चतुर्थी विभक्तेः, सीतायै इत्यपि चतुर्थी विभक्तेः पदम् अस्ति। दीर्घायाः कपाटिकायाः यन्त्रं पतति इत्यत्र अपि दीर्घायाः इति पंचमी विभक्तेः, कपाटिकायाः इत्यपि पंचमी विभक्तेः पदम् अस्ति। कृष्णः कुरूपायाः पूतनायाः दुग्धं पिबति इत्यत्र अपि कुरूपायाः इति षष्ठी विभक्तेः, पूतनायाः इत्यपि षष्ठी विभक्तेः पदम् अस्ति। सत्यायां वार्तायां विश्वसिति, सत्यायाम् इति सप्तमी विभक्तेः, वार्तायाम् इत्यपि सप्तमी विभक्तेः पदम् अस्ति। नपुंसकलिङ्गस्य उदाहरणवाक्यानि पश्यामः। तद्यथा श्वेतं फलकम् अस्ति, पीतं कन्दुकं क्षिपति, तीक्ष्णेन दात्रेण कर्तयति, प्रसिद्धाय मन्दिराय दानं ददाति, उन्नतात् भवनात् पतति, पुरातनस्य मन्दिरस्य द्वारम् अस्ति, श्वेते फलके लिखति। पश्यन्तु, एतेषु वाक्येषु क्रमशः फलकं, कन्दुकं, दात्रेण, मन्दिराय, भवनात्, मन्दिरस्य, फलके इति एतानि पदानि विशेष्यपदानि भवन्ति। तथैव क्रमशः श्वेतं, पीतं, तीक्ष्णेन, प्रसिद्धाय, उन्नतात्, पुरातनस्य, श्वेते इति एतानि पदानि विशेषणपदानि भवन्ति। अत्रापि विशेषण विशेष्य पदानि सप्तसु विभक्तिषु सन्ति। यथा श्वेतं फलकम् अस्ति इत्यत्र पश्यन्तु, अत्र श्वेतम् इति प्रथमा विभक्तेः, फलकम् इत्यपि प्रथमा विभक्तेः पदम् अस्ति। पीतं कन्दुकं क्षिपति इत्यत्र पीतम् इति द्वितीया विभक्तेः,
कन्दुकम् इत्यपि द्वितीया विभक्तेः पदम् अस्ति। तीक्ष्णेन दात्रेण कर्तयति इत्यत्र अपि तीक्ष्णेन इति तृतीया विभक्तेः, दात्रेण इत्यपि तृतीया विभक्तेः पदम् अस्ति। प्रसिद्धाय मन्दिराय दानं ददाति इत्यत्र प्रसिद्धाय इति चतुर्थी विभक्तेः, मन्दिराय इत्यपि चतुर्थी विभक्तेः पदम् अस्ति। उन्नतात् भवनात् पतति इत्यत्र अपि उन्नतात् इति पंचमी विभक्तेः, भवनात् इत्यपि पंचमी विभक्तेः पदम् अस्ति। पुरातनस्य मन्दिरस्य द्वारम् अस्ति इत्यत्र अपि पुरातनस्य इति षष्ठी विभक्तेः, मन्दिरस्य इत्यपि षष्ठी विभक्तेः पदम् अस्ति। श्वेते फलके लिखति इत्यत्र श्वेते इति सप्तमी विभक्तेः, फलके इत्यपि सप्तमी विभक्तेः पदम् अस्ति। प्रिय छात्राः, भवन्तः एतावता ज्ञातवन्तः यत् विशेष्यं विशेषणं च किं भवति। यत् लिङ्गं विशेष्यस्य भवति तदेव लिङ्गं विशेषणस्य भवति इति। यत् वचनं विशेष्यस्य भवति तदेव वचनं विशेषणस्य भवति इति। या विभक्तिः विशेष्यस्य भवति सा एव विभक्तिः विशेषणस्य भवति इति। इदानीम् एतां प्रसिद्धां कारिकाम् अवगन्तुं भवतां क्लेशः न स्यात्। यल्लिङ्गं यद्वचनं या च विभक्तिः विशेष्यस्य, तल्लिङ्गं तद्वचनं सा च विभक्तिः विशेषणस्यापि। अन्वयः: विशेष्यस्य यत् लिङ्गं यत् वचनं या विभक्तिः च भवन्ति, विशेषणस्य अपि तत् लिङ्गं तत् वचनं सा विभक्तिः च भवन्ति। विशेष्य विशेषणभावः संस्कृतभाषायाः वैशिष्ट्यम् अस्ति। अन्यभाषासु विशेष्यं विशेषणम् इति विचारः अस्ति, किन्तु विशेष्यस्य यत् लिङ्गं यत् वचनं या विभक्तिः च भवन्ति, विशेषणस्य अपि तत् लिङ्गं तत् वचनं सा विभक्तिः च भवन्ति इति नियमः तत्र न भवति। पश्यन्तु, हिंदी भाषायां लड़का बुद्धिमान है, लड़के बुद्धिमान हैं, लड़की बुद्धिमान है, लड़कियां बुद्धिमान हैं। आंग्ल भाषायां the boy is intelligent, the boys are intelligent, the girl is intelligent, the girls are intelligent। संस्कृते बालः बुद्धिमान् अस्ति इति पुंलिङ्गे एकवचने, बालाः बुद्धिमन्तः सन्ति इति पुंलिङ्गे बहुवचने, बालिका बुद्धिमती अस्ति इति स्त्रीलिङ्गे एकवचने, बालिकाः बुद्धिमत्यः सन्ति इति स्त्रीलिङ्गे बहुवचने। हिंदी भाषायां ऊंचे पेड़ में चिड़ियां हैं, ऊंचे पेड़ों में चिड़ियां हैं, ऊंचे पेड़ को देखो। आंग्ल भाषायां लुक एट द टॉल ट्री, देयर आर बर्ड्स ऑन द टॉल ट्री, देयर आर बर्ड्स ऑन द टॉल ट्रीज। संस्कृते उन्नतं वृक्षं पश्य, अत्र द्वितीया विभक्ति एकवचनम्। उन्नते वृक्षे खगाः सन्ति, अत्र सप्तमी विभक्ति एकवचनम्। उन्नतेषु वृक्षेषु खगाः सन्ति, अत्र सप्तमी विभक्ति बहुवचनम्। किञ्चित् एतद् अपि स्मरन्तु यत् एकस्मिन् वाक्ये विशेषणद्वयं वा इतोपि अधिकं भवितुम् अर्हति। अत्र कानिचन अनेक विशेषणयुक्तानि वाक्यानि त्रिषु लिङ्गेषु दत्तानि सन्ति। सर्वप्रथमं पुंलिङ्गे, तद्यथा मर्यादा पुरुषोत्तमः अयोध्याधिपतिः श्रीरामः वनं गच्छति। अत्र मर्यादा पुरुषोत्तमः अयोध्याधिपतिः इति पदद्वयं विशेषणपदम् अस्ति। तथा च श्रीरामः इति पदं विशेष्यपदम् अस्ति। मोदकप्रियः लम्बोदरः पार्वतीनन्दनः गणपतिः कल्याणं कुर्यात् इति। अत्र मोदकप्रियः लम्बोदरः
पार्वतीनन्दनः इति पदत्रयं विशेषणपदम् अस्ति। तथा च गणपतिः इति पदं विशेष्यपदम् अस्ति। तथैव स्त्रीलिङ्गे यथा जनकपुत्री धरात्मजा रामप्रिया सीता वनं गच्छति, अत्र जनकपुत्री धरात्मजा रामप्रिया इति पदत्रयं विशेषणपदम् अस्ति। तथा च सीता इति पदं विशेष्यपदम् अस्ति। समृद्धा विशिष्टा भारतीय संस्कृतिः आह्लाददायिनी अस्ति। अत्र समृद्धा विशिष्टा आह्लाददायिनी इति त्रीणि पदानि विशेषणानि सन्ति। तथा च भारतीय संस्कृतिः इति पदं विशेष्यपदम् अस्ति। तथैव च नपुंसकलिङ्गे यथा सुन्दरेण नीलेन कमलेन विभाति सरः, अत्र सुन्दरेण नीलेन विशेषणपदम् अस्ति। तथा च कमलेन इति पदं विशेष्यपदम् अस्ति। पूर्णेन हिमसदृशेन चन्द्रेण विभाति नभः, अत्र पूर्णेन हिमसदृशेन इति विशेषणपदम् अस्ति। तथा च चन्द्रेण इति पदं विशेष्यपदम् अस्ति। अतः वयं ज्ञातवन्तः यत् एकस्मिन् वाक्ये एकस्य अधिकानि अपि विशेषणानि भवन्ति। अत्र पश्यन्तु, अत्र कानिचन मिश्रितानि उदाहरणानि सन्ति। यथा मम वात्सल्यमयी माता मधुरं फलं मुग्धेभ्यः बालकेभ्यः दत्तवती। अत्र विशेषणपदं किम् अस्ति? सत्यं, मधुरम् इति विशेषणपदम् अस्ति। वात्सल्यमयी इत्यपि विशेषणपदम् अस्ति। मुग्धेभ्यः इत्यपि विशेषणपदम् अस्ति। एवं मधुरम् इति कस्य विशेषणं? मधुरम् इति फलम् इति पदस्य विशेषणम्, अतः फलम् इति विशेष्यपदम् अस्ति। अत्र मधुरं फलम् इति विशेष्य विशेषणयोः किं लिङ्गं, का विभक्तिः, किं च वचनम् अस्ति? आम्, विशेष्य विशेषणयोः नपुंसकलिङ्गम् अस्ति, द्वितीया विभक्तिः अस्ति, एकवचनम् अस्ति। वात्सल्यमयी माता इत्यत्र स्त्रीलिङ्गं प्रथमा विभक्तिः एकवचनम् अस्ति। मुग्धेभ्यः इति विशेषणं कस्य अस्ति? बालकेभ्यः इति पदस्य विशेषणम् अस्ति मुग्धेभ्यः। अत्र एतत् पदद्वयम् अपि पुंलिङ्गे चतुर्थी विभक्तौ बहुवचने अस्ति। दक्षिणभारते उन्नतानि मन्दिराणि सन्ति। अत्र विशेषणपदं किम् अस्ति? सत्यम्, उन्नतानि इति विशेषणपदम् अस्ति। एवम् अत्र विशेष्यपदं किम् अस्ति? उत्तमम्, मन्दिराणि इति विशेष्यपदम् अस्ति। अत्र विशेष्य विशेषणयोः किं लिङ्गम् अस्ति? आम्, विशेष्य विशेषणयोः नपुंसकलिङ्गम् अस्ति। उन्नतानि मन्दिराणि च इत्यत्र विभक्तिः का अस्ति? उन्नतानि मन्दिराणि च इत्यत्र प्रथमा विभक्तिः अस्ति। उन्नतानि मन्दिराणि च इति एतयोः वचनं किम्? एतयोः वचनं बहुवचनम् अस्ति। मम भगिनी बुद्धिमती अस्ति। अत्र विशेषणपदं किम् अस्ति? सत्यं, बुद्धिमती इति विशेषणपदम् अस्ति। एवम् अत्र विशेष्यपदं किम् अस्ति? उत्तमं, भगिनी इति विशेष्यपदम् अस्ति। अत्र विशेष्य विशेषणयोः किं लिङ्गम् अस्ति? आम्, विशेष्य विशेषणयोः स्त्रीलिङ्गम् अस्ति। भगिनी बुद्धिमती च इत्यत्र विभक्तिः का अस्ति? भगिनी बुद्धिमती च इत्यत्र प्रथमा विभक्तिः अस्ति। भगिनी बुद्धिमती च एतयोः वचनं किम्? एतयोः वचनम् एकवचनम् अस्ति। देहल्यां सुन्दराणि नूतनानि भवनानि सन्ति। अत्र विशेषणपदं किम् अस्ति? सत्यम्, अत्र सुन्दराणि नूतनानि च इति विशेषणद्वयम् अस्ति। एवम् अत्र विशेष्यपदं किम् अस्ति? उत्तमं, भवनानि इति विशेष्यपदम् अस्ति। अत्र विशेष्य विशेषणयोः किं लिङ्गम् अस्ति? आम्, विशेष्य विशेषणयोः नपुंसकलिङ्गम् अस्ति। सुन्दराणि नूतनानि भवनानि च
इत्यत्र विभक्तिः का अस्ति। सुन्दराणि नूतनानि भवनानि च इत्यत्र प्रथमा विभक्तिः अस्ति। सुन्दराणि नूतनानि भवनानि च इति एतेषां वचनं किम्? एतयोः वचनं बहुवचनम् अस्ति। भ्रष्टैः जनैः देशस्य लुण्ठनं क्रियते। अत्र भ्रष्टैः इति विशेषणं वा विशेष्यं वा? विशेषणम्। एतत् कस्य विशेषणं? जनैः इति पदस्य विशेषणम्। अत्र जनैः इति विशेष्यम् अस्ति, भ्रष्टैः इति विशेषणम्। एतत् पदद्वयम् अपि पुंलिङ्गे तृतीया विभक्तेः बहुवचने अस्ति। दुष्टेन चौरेण वृद्धः मारितः। वदन्तु अत्र दुष्टेन इति कीदृशं पदम् अस्ति? सत्यं, दुष्टेन इति विशेषणपदम् अस्ति। चौरेण इत्यत्र का विभक्तिः अस्ति? चौरेण इत्यत्र तृतीया विभक्तिः अस्ति। सर्वेषु नगरेषु प्रदूषणम् अस्ति। अत्र विशेष्यं किम्? अत्र नगरेषु इति विशेष्यम् अस्ति। विशेष्ये किं लिङ्गम् अस्ति? विशेष्ये नपुंसकलिङ्गम् अस्ति। विशेषणे वचनं किम् अस्ति? सर्वेषु इति विशेषणे बहुवचनम् अस्ति। उत्तमेषु भवनेषु धनिकाः निवसन्ति। भवनेषु इति पदं विशेषणम् उत वा विशेष्यम्? भवनेषु इति विशेष्यम् अस्ति। उत्तमेषु इत्यत्र वचनं किम्? उत्तमेषु इत्यत्र बहुवचनम् अस्ति। अस्तु तावत्। अत्र कानिचन दोषयुक्तानि वाक्यानि सन्ति। तेषां शुद्धरूपं लिखन्तु। सुन्दरं तडागे कमलानि सन्ति। एतत् दोषयुक्तं वाक्यं, यतोहि अत्र तडागे इति विशेष्यपदम् अस्ति। विशेष्ये सप्तमी विभक्तिः अस्ति। सुन्दर इति विशेषणपदम् अस्ति, तत् प्रथमा विभक्तौ अस्ति। अतः दोषः। विशेष्य विशेषणयोः विभक्तिः समाना भवति खलु? विशेषणे अपि सप्तमी विभक्तिः आवश्यकी। अतः शुद्धं वाक्यं भवति सुन्दरे तडागे कमलानि सन्ति इति। उन्नतः पर्वतं पश्यतु। शुद्धं रूपं किं भवति? उन्नतं पर्वतं पश्यतु इति शुद्धं रूपम् अस्ति। यतोहि अत्र पर्वतम् इति विशेष्यपदम् अस्ति, उन्नतः इति विशेषणपदम् अस्ति। पर्वतम् इति विशेष्ये द्वितीया विभक्तिः एकवचनं च अस्ति। अतः विशेषणे अपि द्वितीया विभक्तिः एकवचनं भवति। शुद्धं वाक्यं भवति उन्नतं पर्वतं पश्यतु इति। क्रुद्धं व्याघ्रेण हरिणः मारितः। शुद्धं वाक्यं किं भवति? आम्, क्रुद्धेन व्याघ्रेण हरितः मारितः इति। यतोहि अत्र विशेष्ये तृतीया विभक्तिः अस्ति, अतः विशेषणे अपि तृतीया विभक्तिः भवति। क्रुद्धम् इत्यस्य स्थाने क्रुद्धेन इति शुद्धरूपं भवति। सर्वे नागरिकाणां समानः अधिकारः अस्ति। अत्र नागरिकाणाम् इति पदं विशेष्यम् अस्ति। सर्वशब्दः विशेषणम् अस्ति। नागरिकाणाम् इति पदं नागरिक इति पुंलिङ्गपदस्य षष्ठी विभक्तिः अस्ति। बहुवचनम् अपि अस्ति। अतः सर्व इति शब्दस्य अपि पुंलिङ्गे षष्ठी विभक्तेः बहुवचनम् अपेक्षितम्। किन्तु सर्वे शब्दाः प्रथमा विभक्तौ अस्ति। अत्र दोषः अस्ति। सर्वशब्दस्य पुंलिङ्गे षष्ठी विभक्ति बहुवचनम् अस्ति सर्वेषाम् इति। अतः शुद्धं वाक्यम् अस्ति सर्वेषां नागरिकाणां समानः अधिकारः अस्ति। तीक्ष्णेन छुरिकया फलं कर्तयति। अत्र शुद्धं रूपं किं भवति? पश्यन्तु, अत्र छुरिकया इति विशेष्यपदम् अस्ति। छुरिका इति स्त्रीलिङ्गशब्दस्य तृतीया विभक्तेः एकवचनम् अस्ति। अतः विशेषणम् अपि स्त्रीलिङ्गे तृतीया विभक्तेः एकवचनं भवेत्। अत्र विशेषणपदं तीक्ष्णेन इति तृतीया विभक्तौ एकवचने तु अस्ति, किन्तु पुंलिङ्गे अस्ति। अस्य स्त्रीलिङ्गे तृतीया विभक्तेः एकवचनं तीक्ष्णया इति भवति। अतः शुद्धं वाक्यं
तीक्ष्णया छुरिकया फलं कर्तयति इति। परीक्षा कठिनम् आसीत्। अत्र शुद्धं वाक्यं किं भवति पश्यन्तु। परीक्षा इति विशेष्यपदम् अस्ति। स्त्रीलिङ्गे प्रथमा विभक्तेः एकवचनम् अस्ति। अतः कठिनम् इति विशेषणपदम् अपि स्त्रीलिङ्गे प्रथमा विभक्तेः एकवचनं भवेत्। किं भवति? अहं कठिना इति। तर्हि शुद्धं वाक्यं किं भवति? परीक्षा कठिना आसीत् इति। सा बुद्धिमान् छात्रा अस्ति। अत्र का त्रुटिः अस्ति? अत्र छात्रा इति विशेष्यपदं स्त्रीलिङ्गे प्रथमा विभक्तेः एकवचनम् अस्ति। बुद्धिमान् इति विशेषणपदं तु पुंलिङ्गे अस्ति। अस्य स्त्रीलिङ्गे प्रथमा विभक्तेः एकवचनं बुद्धिमती इति भवति। अतः त्रुटिरहितं वाक्यं भवति सा बुद्धिमती छात्रा अस्ति इति। कर्मकरः द्वे हस्ताभ्यां कार्यं करोति। अत्र शुद्धं रूपं किं भवति? अत्र हस्ताभ्याम् इति विशेष्यपदं पुंलिङ्गे तृतीया विभक्तेः द्विवचनम् अस्ति। द्वे इति विशेषणपदं नपुंसकलिङ्गे अस्ति। प्रथमा विभक्तिरूपम् अस्ति। अस्य पुंलिङ्गे तृतीया विभक्तेः द्विवचनं द्वाभ्याम् इति आवश्यकम्। तदा शुद्धं वाक्यं भवति कर्मकरः द्वाभ्यां हस्ताभ्यां कार्यं करोति इति। निर्धनं जनेभ्यः साहाय्यं करणीयम्। कीदृशेभ्यः जनेभ्यः साहाय्यं करणीयम्? आम्, निर्धनेभ्यः जनेभ्यः साहाय्यं करणीयम् इति। यतोहि अत्र जनेभ्यः इति विशेष्ये चतुर्थी विभक्तिः अस्ति। अतः विशेषणे अपि चतुर्थी विभक्तिः भवेत्। निर्धनम् इत्यस्य स्थाने निर्धनेभ्यः इति शुद्धरूपं भवति। मनोहरे वाटिकायां जनाः अटन्ति। अत्र शुद्धं वाक्यं किं भवति? मनोहरायां वाटिकायां जनाः अटन्ति इति शुद्धं वाक्यं भवति। यतोहि विशेष्य विशेषणयोः विभक्तिः समाना भवति खलु। अत्र वाटिकायाम् इति विशेष्यपदम् अस्ति। स्त्रीलिङ्गम् अस्ति। एकवचनम् अस्ति। मनोहरे इति विशेषणपदम् अस्ति। पुंलिङ्गे अस्ति। अस्य स्त्रीलिङ्गे सप्तमी विभक्तेः एकवचनम् आवश्यकम्। किं भवति? सत्यं मनोहरायाम् इति। अतः शुद्धं वाक्यं भवति मनोहरायां वाटिकायां जनाः अटन्ति इति। नगरे भवनानि बहवः सन्ति। अत्र त्रुटिः का अस्ति? अत्र बहवः इति पदम् अशुद्धम् अस्ति। यतोहि अत्र भवनानि इति विशेष्यपदं नपुंसकलिङ्गे प्रथमा विभक्तेः बहुवचनम् अस्ति। अतः बहवः इति विशेषणपदम् अपि नपुंसकलिङ्गे प्रथमा विभक्तेः बहुवचनं भवेत्। किं भवति? सत्यं बहूनि इति। अतः शुद्धवाक्यं भवति नगरे भवनानि बहूनि सन्ति इति। अस्मिन् भागे विशेष्यस्य यत् लिङ्गं यत् वचनं या विभक्तिः च भवन्ति विशेषणस्य अपि तत् लिङ्गं तत् वचनं सा विभक्तिः च भवन्ति इति वयं पठितवन्तः। एवं प्रकारेण वयं विशेष्य विशेषणभावः इति विचारं पठितवन्तः। अग्रे पुनर्मिलामः। धन्यवादः।